ఇప్పుడు లీలా కళ్యాణంలో భాగంగా తలంబ్రాలు అనేటటువంటి విశేషాన్ని ఇప్పుడు జరిపిస్తూ ఉన్నారు. ओम प्रजापति स्त्रियां यशः पुष्कयोरततात्सवं कालस्य वृत्तिमानन्दं तस्याग्ने भागये हवाः ओमः करोड आनन्दः पुष्कयोर्निहितः सपः स्मृतेव कामस्य द्रव्याणि यज्ञस्य काम्यप्रयः ददामीत्यग्निर्वदति तथेति वायुराहततो हन्तेति सत्येन्द्राः आदित्यः सत्यवोदिति तापस्तत्सत्यलाभरन् यशो यज्ञस्य दक्षिणाम्। ओम प्रजापति स्त्रियां यशः पुष्कयोरततात्सवं कामस्य वृत्तिमानन्दं तस्याग्ने भागये हवाः ओमः करोड आनन्दः पुष्कयोर्निहितः सपः स्मृतेव कामस्य द्रव्याणि दक्षिणानां प्रतिग्रहे मनदश्चित्तमायोजनं राजसव्यवशेवहे पशूनां रोमन्नस्य यशस्येषयनाम्मनि प्रजामेकामः समृद्ध्यताम् प्रजामेकामः समृद्ध्यताम्।